शरणमहं प्रपद्ये यं ब्रह्मा वरुणेन्द्र रुद्र मरुता स्तुनन्ति दिव्यैः स्तवैर्वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः. ॐ श्रीपरमात्मने नमः. अथ तृतीयोऽध्यायः. अर्जुन उवाच ज्यायसि चेत् कर्मणस्ति मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणे ववाक्येन बुद्धिं मोहयसि भवे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयां. श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नः ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न तु सन्निशना देव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्म कृत् कार्यदेहवशः कर्म सर्व प्रकृति जयगुणैः कर्मेन्द्रियाणि संयमे ये अस्ति मनसा स्मरन् इन्द्रियार्थं विमूढात्मा मिथ्याचारः स उच्यते. यस्तुन्द्रियाणि मनसा नियम्या रभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते. नियतं कुरु कर्म त्वं कर्म ज्यायो ह्य कर्मणः शरीर यात्रा पिचते न प्रसिद्धेत कर्मणः यज्ञार्थात् कर्मणो नेत्र लोकोऽयं कर्मन्दनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर. स यज्ञः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविशद्व मे सभोस्तुष्टकामधो देवान् भावयता अनेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यत इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञे भाविताः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिलविषये भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्या धनसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विधि ब्रह्माक्षरे समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रदेशितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ सजीवति यस्तात्मरतिरेव स्यादातृतिर्थः समानवः आत्मनेव सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृते नार्थो न कृते निःकर्षन न चाशसरभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादशक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव संसिद्धिमाश्रिता जनकादयः लोकसङ्ग्रमेवापि संशोषन् कर्तुमर्हसि यद्दाचरति श्रेष्ठस्तत् देवे तरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तुं वाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्त्रितः मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः उच्छिदेयु ूरिमे लोका न कुर्यां कर्म चेदहं सङ्कटस्य कर्ता स्याम् उपहन्यामि महाप्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांसतः सक्ताः शिकेर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनये दज्ञानां कर्मसङ्गिनां जोषे सर्वकर्माणि विद्यान्युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्विद् महाबाहो गुणकर्मविभागः गुणागुणेषु वर्धन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णभिन्नविचालयत् मयि सर्वाणि कर्माणि सन्स्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युद्धस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवः सदावन्तो न श्रूयन्तो मुच्यन्ते तेऽपि कर्मभि ते तदवे श्रूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तान् विद्युन सर्वज्ञानविमूढास्तान् विद्युनष्टा न चेतसः सत्संचरिते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं याति भूतानि निग्रहः किं करिष्यति इन्द्रियस्यन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयर्नवसमागच्छेत् तव ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावह. अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिशन्नपि वा अर्षणीयबलादिव नियोजितः. श्रीभगवान् उवाच कामयेश क्रोधयेश रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येन मिह वैरिणं धूमेन ब्रियते बन्निर्यथा दर्शोमलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण नरेण च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठा नमुच्यते एतैर्विमोहय तेष ज्ञानमावृतदेहिनौ तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप
आत्मानं प्रदहि हेनं ज्ञान विज्ञान नाशनम इन्द्रियाणि पराणि आहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतास्तु सः एवं बुद्धे परं बुद्ध्वा समस्तभ्यात्मानमात्मनः जय शत्रु महाबाहो कामरूपं दुराशलम् ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णसंवादे कर्मयोगो नाम तृतीयोऽध्यायः श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिबसामृतमेत देव गोविंद दामोदर माधवेति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांगपाणि गोविंद दामोदर माधवेति जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि वयमनुचरमोख्या कर्मभिस्ते मनोज्ञै स्थैहदिति सुतेन प्रापिता बाहकत्वं सतुजनपरितापं तत्कृतं जानता ते नरहर उपनीतः पञ्चतां पञ्चविंश सकलमुभन भुवन मध्ये निर्धनास्तेऽपि निवसति हृदयेषां श्रीहरेर्भक्तिरेका हरिरपि निजलोकं सर्वथातो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्ध वयमनुचरमुख्या कर्मभिस्ते मनोज्ञैस्तै हृदि सुतेन प्रापिता बाहकत्वं सत्जनपरितापं तत्कृतं जानता ते नरहर उपनीत पञ्चतां पञ्चविंश इति च परमगुह्यम् सर्वसिद्धान्त सिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथा तो निर्मलं नास्ति किञ्चित् पिव परसुखहेतोर्द्वादशस्कन्धसारं यैदमनुशृणोति श्रावयेद्वा मुरारेश्चरितमृतकीर्तेर्वर्णितं व्यासपुत्रे जगदगविदलं तद्भक्तसत्कर्णपूरं भगवति कृतचित्तो याति तत्क्षेमधाम भवभयमपहन्तुं ज्ञानविज्ञानसारं निगमकृतुपजहरे भृङ्गवद्वेदसारम् अमृतमुदितश्चापायद्भृत्यवर्गान् पुरुषमृषभमाद्यं कृष्णसंज्ञं नतोऽस्मि पुरुषमृषभमाद्यं कृष्णसंज्ञं नतोऽस्मि श्वशुकनिवृत्तचेतास्तद्विदस्तान्यभावो व्यजितरुचिरलीला कृष्णसारस्तदीयं व्यतन्तकृपया यस्तत्त्वदीपं पुराणं तमखिल विजिनग्नं व्यासशूनु नतोऽस्मि बोलिए श्री कृष्णचंद्र भगवान की जय श्री गीता श्री भगवद गीता की जय गीता माता की जय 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 श्री राधे श्याम हर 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 महादेव राष्ट्रदेव पशुपतिनाथ की जय मुक्तिनाथ भगवान की जय गुहेश्वरी माता की जय बागमती गंगा की जय कौशिक कौशिकी की जय श्री कृष्ण गंडकी माता की जय ऋषिकेश भगवान की जय रैना देवी की जय श्रीदेवी सहित भूदेव श्रीदेवी भूदेवी सहित श्वेत बराह देवता की जय सद्गुरु भगवान की जय जगत गुरु कृपाल जी महाराज की जय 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 श्री राधे श्याम हर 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 महादेव।